जनजातीयः गौरवदिवसः अस्ति। अद्य भगवतः बिरसा मुण्डा इत्यस्य जन्मस्थलीं उलिहातु इत्यत्र गच्छेत् प्रधानमन्त्री मोदी। तत्र कुर्यात् विकसितभारतसङ्कल्पयात्रायाः शुभारम्भम्। प्रधानमन्त्री कृषकसम्माननिधेः 15-क्रमिकं देयमपि अद्यैव प्रदास्यते। मध्यप्रदेश छत्तीसगढ़ राज्ययोः द्वितीयचरणस्य विधानसभा निर्वाचनप्रचारः अद्य विरमेत। तत्रैव तेलङ्गानाराज्ये प्रत्याशिनां नामानि प्रतिस्वीकरणस्य अन्तिमं दिनम् अद्य। राजस्थान राज्यस्य बायतु इत्यत्र अद्य प्रधानमन्त्री मोदी कुर्यात् नैर्वाचनिकप्रचारयात्राम्। छत्तीसगढ़ राज्ये अमितशाहः अथ च जेपी नड्डा सम्भालयेत् प्रचारकार्यम्। मध्यप्रदेशे अद्य मल्लिकार्जुन खड़गेः, प्रियंका गान्धिः अथ च कमलनाथः अपि कुर्युः जनसभाः। अद्य वाणिज्यिककृष्णाङ्गारखातेभ्यः 8मः प्रतिक्रोशक्रमः समारभेत। विक्रयाय उपलब्धाः भवेयुः 35 कृष्णाङ्गारखाद्यः। सैन फ्रांसिस्को इत्यत्र वाणिज्योद्योगमन्त्री पीयूष गोयलः लेम्स रिसर्च इत्यस्य अध्यक्षं टिम आर्चर इत्येतम् अमिलत्। भारतात् सेमीकण्डक्टर इत्यस्मिन् क्षेत्रे निवेशावसरेषु तत्र अभवत् चर्चा। संयुक्त राज्य अमेरिका इस्राएल देशस्य कथनं समर्थितवान्। उक्तवान् यत् हमास समूहं विरुध्य सैन्यकार्याचरणाय अल शिफा चिकित्सालयस्य प्रयोगस्य अस्ति प्रमाणम्। प्रमुखाधिकारिषु कृताः प्रतिबन्धाः। न्यूजीलैंड दलेन सह उपान्त्यचक्रे क्रीडितुं सिद्धं भारतीयं दलम्। अद्य मुम्बईस्थिते वानखडे क्रीडाङ्गणे भवेत् परस्परं साम्मुख्यम्। रोहित शर्मा उक्तवान् पणकविजयः न भवेत् महत्कारणम्। अभिवादये, अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी द्विदिनात्मिकीं यात्राम् उद्दिश्य गतदिने झारखण्डराज्यं गतः, यत्र प्रधानमन्त्री अद्य अर्थात् नवंबर मासस्य 15 दिनाङ्के रांचीनगरे भगवतः बिरसा मुण्डा मेमोरियल पार्क इत्यत्र अथ स्वतन्त्रतासेनानीनां संग्रहालयं गच्छेत्। तदनन्तरं सः भगवतः बिरसा मुण्डा इत्यस्य जन्मस्थलीम् उलिहातु ग्रामं प्राप्य तदीयप्रतिमायां पुष्पाञ्जलिम् अर्पयेत्। अत्रान्तरे खूंटीस्थले प्रधानमन्त्री तृतीय जनजातीय गौरवदिवसम् उपलक्ष्य आयोक्ष्यमाणे एकस्मिन् कार्यक्रमे सहभागितां समाचार्य विकसितभारतसङ्कल्पयात्रायाः शुभारम्भम् अपि कुर्यात्। सममेव प्रधानमन्त्री तत्र 24,000,00,000,000-मूल्यव्ययस्य विशेषतः वञ्चितजनजातीयसमूहाभियानस्य शुभारम्भं समाचरेत्। सः तत्र कृषकसम्माननिधियोजनायाः अन्तर्गतं प्रदीयमानम् आर्थिकपुटकमपि प्रकाशयिष्यति। युगपदेव सः झारखण्डराज्ये अनेकासां विकासपरियोजनानाम् उद्घाटनं शिलान्यासं च करिष्यति। मध्यप्रदेशे आगामि विधानसभा निर्वाचनेभ्यः प्रवर्तमानस्य प्रचाराभियानस्य अद्य अन्तिमं दिनमस्ति। अत्रान्तरे सर्वेषां दलानां वरिष्ठाः नेतारः मतदातॄन् आकृष्टुं सर्वात्मना प्रयतन्ते। भारतीय जनता पार्टी इति दलपक्षतः अनेके वरिष्ठाः नेतारः प्रदेशस्य विभिन्नेषु जनपदेषु नैर्वाचनिकजनसभाः समाचरिष्यन्ति। अत्र क्रमे मुख्यमंत्री शिवराज सिंह चौहानः, उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः, केन्द्रीय मंत्री नरेन्द्र सिंह तोमरः, ज्योतिरादित्य सिंधिया, स्मृति ईरानी अथ च महाराष्ट्रस्य उपमुख्यमंत्री देवेन्द्र फडणवीसः दलस्य प्रत्याशिनां समर्थने निर्वाचनप्रचारं करिष्यन्ति। ध्येयमस्ति यत् प्रदेशे नवंबर मासस्य 17 दिनाङ्के मतदानम् अनुष्ठास्यते। तत्रैव कांग्रेस दलस्य नेतारः अपि निर्वाचनप्रचारस्य अन्तिमे दिने अद्य मतदातॄन् स्वदलपक्षे समर्थनाय प्रयतिष्यन्ति। अत्रान्तरे कांग्रेस दलस्य राष्ट्रीय अध्यक्षः मल्लिकार्जुन खड़गेः, राष्ट्रीय महासचिवा प्रियंका गान्धिः,
पूर्व मुख्यमंत्री कमलनाथः अथ अनेके वरिष्ठ नेतारः विभिन्नासु विधानसभासु जनसभाः सम्बोधयिष्यन्ति। छत्तीसगढ़ राज्ये नवंबर मासस्य 17 दिनाङ्के 70 आसनेभ्यः द्वितीयचरणात्मकमतदानाय प्रचारः अद्य समाप्नोति। अतः सकलदलानां वरिष्ठनेतारः प्रचाराभियाने लग्नाः सन्ति। अद्य भूपेश बघेलस्य विरोधे एकतः भाजपादलं जनसभां सम्बोधयिष्यति। तत्रैव भूपेश बघेलं समेत्य अनेके वरिष्ठाः कांग्रेसदलस्य नेतारः तत्र जनसभाः उद्बोधयिष्यन्ति इति। तेलंगानाराज्ये निर्वाचनप्रचाराभियानं चरमस्तरे अस्ति। विविधानि राजनीतिकदलानि मतदातॄन् स्वपक्षे कर्तुं सर्वथा प्रयतमानानि सन्ति। तेलंगाना विधानसभा निर्वाचनाय पूरितेषु नामाङ्कनपत्रेषु तावत् 6,600 प्रत्याशिनां नामाङ्कनपत्राणि निरस्तीकृतानि। अधुना च आहत्य 98,28% प्रत्याशिनः निर्वाचने सहभागिनः सन्ति। तावत् तेलंगाना राज्ये निर्वाचन प्रक्रियातः नाम प्रतिस्वीकर्तुम् अद्य अन्तिमं दिनमस्ति। अत्र 19,100 विधानसभा निर्वाचनक्षेत्रेभ्यः नवंबर मासस्य 30 दिनाङ्के मतदानं भविष्यति। सर्वेषु 5 मिजोरम, छत्तीसगढ़, मध्यप्रदेश, राजस्थान, तेलंगाना राज्येषु मतगणना तावत् दिसंबर मासस्य 3 दिनाङ्के भविष्यति। राजस्थानस्य सकलेषु 200 विधानसभासनेषु नवंबर मासस्य 25 दिनाङ्के मतदानम् अनुष्ठास्यते। तत्र अद्य प्रधानमन्त्री नरेन्द्र मोदी बायतुस्थले नैर्वाचनिकीं जनसभां सम्बोधयिष्यति। महत्वपूर्णाय बायतु विधानसभासनाय कांग्रेसदलेन हरीश चौधरी प्रत्याशित्वेन उद्घोषितः अस्ति। तत्रैव भाजपादलपक्षतः तत्र बालाराम मुण्डः प्रत्याशित्वेन उद्घोषितः अस्ति। कृष्णांगार मंत्रालयः अद्य प्रभृति आहत्य 35 वाणिज्यिक कृष्णांगार खातेभ्यः 8मः क्रमाङ्कः प्रतिक्रोशक्रमः समारप्स्यते। अत्र 14 कृष्णांगार खाद्यः पूर्णतया अथ 21 कृष्णांगार खाद्यः आंशिकतया सज्जिताः सन्ति। अवधेयं यत् कृष्णांगारक्षेत्रे भारतम् आत्मनिर्भरं निर्मातुम् एषः महत्वपूर्णः पदक्रमः अस्ति। एताभ्यः खातेभ्यः प्राप्तानां कृष्णांगाराणाम् उपयोगः वैयक्तिकप्रयोगाय, विक्रयार्थम् उत अन्येषु कार्येषु अपि कर्तुं शक्यते। केंद्रीय वाणिज्योद्योग मंत्री पीयूष गोयलः इंडो पैसिफिक इकोनॉमिक फ्रेमवर्क इत्यस्मिन् उपवेशने सहभागितां समाचरितुं संयुक्तराज्यामेरिकादेशं गतः अस्ति। लेम रिसर्च इत्यस्य अध्यक्षं टिम आर्चर इत्येतं सम्मिल्य भारतात् सेमीकंडक्टर इत्यस्मिन् क्षेत्रेषु निवेशावसरेषु तत्र चर्चां कृतवान्। अत्रान्तरे सः सैन् फ्रान्सिस्को स्थले न्यूजीलैंड देशस्य स्वीय समकक्षं डेमियन ओकॉनर इत्यनेन समं द्विपक्षीयोपवेशनं समाचरितवान्। तत्रैव पीयूष गोयलः इंडोनेशिया देशस्य आर्थिक प्रकरण समन्वय मन्त्रिणा समम् अपि द्विपक्षीयोपवेशनं कृत्वा अनेकेषु प्रकरणेषु चर्चां कृतवान्। सैन् फ्रान्सिस्को स्थले इंडिया यूएसए इनोवेशन हैंडशेक इनिशिएटिव इत्यत्र केन्द्रिते संयुक्त प्रविधि कार्यक्रमे सचिवं रायमोंडो इत्यमुम् अपि सह मिलितवान्। मंगलवासरे नवदिल्ल्यां प्रगति मैदानस्थले ऐषमः 42तमस्य अन्ताराष्ट्रिय व्यापार मेलकस्य औपचारिकम् उद्घाटनम् अभवत्। वाणिज्योद्योगराज्यमन्त्री अनुप्रिया पटेलः मेलकम् उद्घाटितवती। 14 दिनात्मके अत्र मेलके 13 देशानां प्रदर्शकाः सम्मिलिताः सन्ति, यस्य विषयः वसुधैव कुटुम्बकम् इति अस्ति। तत्रैव केन्द्रीय विद्युत् नवीकरणीयोर्जा मंत्री आर.के. सिंहः मेलके विद्युत् मंत्रालयस्य मण्डपम् उद्घाटितवान्। नीति आयोग सदस्यः च वी.के. पॉल इत्येषः स्वास्थ्य मण्डपं तत्र उद्घाटयत्। केन्द्रीय मंत्री अनुराग सिंह ठाकुरः छत्तीसगढ़ राज्यस्य रायपुरे मंगलवासरे पत्रकारवार्तां सम्बोधयन् विज्ञापितवान् यत् प्रवञ्चनायाम् असत्यकथने च कांग्रेस दलस्य सिद्धता अस्ति। भूपेश बघेल प्रशासने पीएसए वञ्चनाम् आलक्ष्य सह तदीयं प्रशासनं भृशम् आलोचितवान्। तेन उक्तं यत् कांग्रेस दलस्य सर्वकथनानि असत्यानि भवन्ति। पीएससी स्कैम दिया, कांग्रेस के परिवार के लोगों को ही 3-3 को रोजगार मिला, लेकिन छत्तीसगढ़ के नौजवान को नहीं मिला।
गारंटी फेल, कांग्रेस फेल। कहा था छात्र छात्राओं को मुफ्त सार्वजनिक परिवहन की सुविधा देंगे, गारंटी फेल, कांग्रेस फेल। वायदा किया था इन्होंने कि प्रत्येक ग्रामीण भूमिहीन 5 सदस्यीय परिवार को जमीन भी देंगे घर और बाड़ी के लिए, नहीं दी, गारंटी फेल, कांग्रेस फेल। वायदा किया था कि 50,000 रिक्त पदों को भरेंगे, शिक्षकों को नहीं भरे, गारंटी फेल, कांग्रेस फेल। और यही नहीं, यहां तो गोठान घोटाला हुआ, गौ माता का श्राप, कांग्रेस साफ। इस्राएल देशेन गाजास्थिते अल शिफा इत्याख्ये चिकित्सालये सहसान्वीक्षणं प्रवर्तितम्। अथ हमासः आत्मसमर्पणाय कथितः। गाजा स्वास्थ्यमन्त्रालयस्य प्रवक्ता उक्तवान् यत् इस्राएल देशेन अधिकारिणः कथिताः आसन् यत् तेन अल शिफा इत्याख्ये चिकित्सालये सहसान्वीक्षणं प्रवर्तयिष्यते। गोस्वामी तुलसीदास विरचितस्य श्रीरामचरितमानसग्रन्थस्य क्रोएशिया भाषायाम् अनुवादः अनतिचिरम् एव लोकार्पितः जातः। क्रोएशिया मूलस्य परं दीर्घकालाच्च भारतनिवासी स्वामी ज्ञानेश्वरपुरी अस्य प्रसिद्धस्य ग्रन्थस्य अनुवादम् अकरोत्। ग्रन्थप्रकाशनं हिन्दू रिलीजियस् सोसैटी ऑफ क्रोएशिया इत्यनया संस्थया कृतम्। संस्थायाः अध्यक्षः स्वामी विवेकपुरी संसूचितवान् यत् एतस्मै अनुवादकार्याय स्वामी ज्ञानेश्वरपुरी 10 वर्षाणि समर्पितवान्। क्रोएशिया राजधान्यां जाग्रेब नगरे भारतीयः राजदूतः राजकुमार श्रीवास्तवः एतं ग्रन्थं लोकार्पितवान् आसीत्। पुनश्च रियेका स्थाने अपि अस्य लोकार्पणकार्यक्रमः आयोजितः। एतस्मिन् अवसरे रियेका इत्यत्र आयोजिते कार्यक्रमे संस्कृतप्राध्यापकः प्रोफेसर चंद्रभूषण झा, डॉक्टर कॉर्नेलिया अथ च डॉक्टर मीनू कृष्णः श्रीरामचरितमानसग्रन्थम् आधारितं सविस्तरं व्याख्यानं कृतवन्तः। प्रोफेसर झा एतस्मिन् क्रमे सभां सम्बोधयन् विज्ञापितवान् यत् श्रीरामचरितमानसग्रन्थस्य संस्कृतभाषायाम् अपि अनुवादद्वयं प्रकाशितम् अस्ति इति। ऐषमः विश्वचषक क्रिकेट क्रीडायाः अन्तर्गतं प्रथमा उपान्त्यचक्रीया स्पर्धा अद्य भारत न्यूजीलैंड दलयोः मध्ये मुम्बई स्थिते वानखेडे क्रीडाङ्गणे खेलिष्यते, यत्र दलद्वयमपि स्पर्धां जेतुं सर्वात्मना प्रयतिष्यते। अत्र स्पर्धायां विजेतृदलं विश्वचषक स्पर्धायाः निर्णायकचक्रे प्रवेशं प्राप्स्यति। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।